आज आपके सभी शत्रुओं का सर्वनाश होना तय है भक्तों, क्योंकि जब न्याय मौन हो जाए और अधर्म शंख बजाने लगे, तब सबसे पहले स्वयं काल भैरव ही आते हैं, जो काल के भी काल हैं, तांडव के अधिपति हैं, जो दुष्टों को सर्वनाश करने वाले और भक्तों को अभय देने वाले हैं। जब भैरव जागते हैं तो दुष्ट शत्रुओं का कदम उठने से पहले ब्रह्मास्त्र उठता है। भक्तों, आज जो आप सुनने जा रहे हैं वो मंत्र नहीं, भगवान भैरव का ब्रह्मास्त्र है। वो ब्रह्मास्त्र जो आपके चारों ओर एक अदृश्य कवच बनाएगा और जो भी आपका शत्रु आपको दुख देने, साजिश करने या प्राण लेने की चेष्टा करेगा, वो दुष्ट पापी शत्रु तुरंत भस्म हो जाएगा। भक्तों, हर बार जब ये मंत्र आपके कानों से गुजरेगा, शत्रु का कोई ना कोई तंत्र टूटेगा और आपके भाग्य का बंद द्वार खुलेगा। भक्तों, इस मंत्र को अपने घर में रोज चलाइए, सच्ची श्रद्धा भाव से संख्या के अनुसार पूरा 108 बार सुनिए और देखिए कि कैसे आपके जीवन में काल भैरव की रक्षा और वरदान उतरते हैं। आपकी सभी मनोकामनाओं की पूर्ति अभी से होने लगेगी। भक्तों, सच्ची श्रद्धा भाव से पूरा सुनिए। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबंध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबंध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबंध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबंध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबंध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबंध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबंध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः शम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूपप्रदर्शिने अद्वैतस्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्धविमोचाय अधसंहारकारिणे नमः सम्भवे भैरवाय सर्वसिद्धिप्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रुविनाशकाय सर्वार्थसिद्धिप्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। ॐ योगिनां पतये नित्यं नवरूप प्रदर्शिने अद्वैत स्वरूपाय विश्वनाथाय शाश्वताय दुष्टबन्ध विमोचाय अधसंहारकारिणे नमः संभवे भैरवाय सर्वसिद्धि प्रदायिने। ॐ नमः श्री भैरवाय सर्वदुष्टहराय सर्वशत्रु विनाशकाय सर्वार्थ सिद्धि प्रदाय स्वाहा। अगर आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को खुशहाल बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए भगवान भैरव पर भरोसा रखें और जब भी मौका मिले चिंता से मुक्त होकर इस मंत्र उच्चारण पाठ को बजाकर पूरा जरूर सुने। आपकी सभी मनोकामनाओं की पूर्ति शीघ्र होगी भक्तों।